एकषष्टितमः सर्गः मधुवनप्रवेशः ततो जाम्बवतो वाक्यम् अगृह्णतवनौकसः अङ्गदप्रमुखा वीरा हनूमांश्च महाकपिः प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राग्रं परित्यज्य पुप्लुवप्लवगर्षभाः मेरुमन्दरसङ्काशा मत्ता इव महागजाः छादयन्त इवाकाशं महाकाया महाबलाः सभाज्यमानं भूतैः तमात्मवन्तं महाबलं हनुमन्तं महावेगं वहन्त इव दृष्टिभिः राघवे चार्थनिर्वृत्तिं कर्तुं च परमं यशः समाधाय समृद्धार्थाः कर्मसिद्धिभिरुन्नताः प्रियाख्यानोन्मुखाः सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारे निश्चितार्था मनस्विनः प्लवमानाः खमुत्पत्य ततस्ते काननौकसः नन्दनोपममासेदुः वनं द्रुमलतायुतं यत्तन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरं यद्रक्षति महावीर्यः सदा दधिमुखः कपिः मातुलः कपिमुख्यस्य सुग्रीवस्य महात्मनः ते तद्वनमुपागम्य बभूवुः परमोत्कटाः वानरा वानरेन्द्रस्य मनःकान्ततमं महत् ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महत् कुमारम् अभ्ययाचन्त मधूनि मधुपिङ्गलाः ततः कुमारस्तान् वृद्धान् जाम्बवत् प्रमुखान् कपीन् अनुमान्य ददौ तेषां निसर्गं मधुभक्षणे ततश्चानुमताः सर्वे सम्प्रहृष्टावनौकसः मुदिता प्रेरिताश्चापि प्रनृत्यन्तो भवंस्ततः गायन्ति केचित् प्रणमन्ति केचिन्नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचित् विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचिदुपाश्रयन्ते परस्परं केचिदुपाक्रमन्ते परस्परं केचित् उपब्रुवन्ते परस्परं केचित् उपारमन्ते द्रुमाद् द्रुमं केचित् अभिद्रवन्ति क्षितौ नगाग्रान्निपतन्ति केचित् महीतलात् केचित् उदीर्णवेगा महाद्रुमाग्राण्यभिसम्पतन्ति गायन्तमन्यप्रहसन्नुपैति हसन्तमन्यप्ररुदन्नुपैति रुदन्तमन्यप्रणदन्नुपैति नदन्तमन्यप्रणुदन्नुपैति समाकुलं तत्कपिसैन्यमासीत् मधुप्रपानोत्कटसत्त्वचेष्टं न चात्र कश्चिन्न बभूवमत्तो न चात्र कश्चिन्न बभूव तृप्तः ततो वनं तैः परिभक्ष्यमाणं द्रुमांशविध्वंसि तपत्रपुष्पान् समीक्षकोपादधिवक्त्रनामा निवारयामास कपिः कपींस्तान् स तैः प्रवृद्धैः परिभत्स्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकारभूयो मतिमुग्रतेजा वनस्य रक्षां प्रतिवानरेभ्यः उवाच कांश्चित् परुषाणि दृष्टम् असक्तमन्यांश्च तलैर्जघान समेत्य कैश्चित् कलहं चकार तथैव साम्नोपजगाम कांश्चित् सतैर्मदात्सम्परिवार्यवाक्यैः बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शितस्त्यक्तभयैः समेत्य प्रकृष्यते चाप्यन व्यक्ष्यदोषं न कैस्तु दन्तो दशनैर्दशन्तस्तलैश्च पादैश्च समापयन्तः
मदात् कपिं तं कपयः समग्रा महावनं निर्विषयं च चक्रुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशति सहस्रिकायां संहितायां सुंदरकांडे मधुवन प्रवेशो नाम एकषष्टितमः सर्गः। द्विषष्टितमः सर्गः। दधिमुखखिलीकारः। तानुवाच हरिश्रेष्ठो हनुमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवत वानराः। अहमावारयिष्यामि युष्माकं परिपन्थिनः। श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोऽङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु। अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया। अकार्यमपि कर्तव्यं किमङ्गपुनरीदृशम्। अङ्गदस्य मुखाच्छ्रुत्वा वचनं वानरर्षभाः। साधु साध्विति संहृष्टा वानरा प्रत्यपूजयन् पूजयित्वाङ्गदं सर्वे वानरा वानरर्षभम्। जग्मुर्मधुवनं यत्र नदीवेगा इव द्रुतं ते प्रविष्टा मधुवनं पालानाक्रम्य वीर्यतः। अतिसर्गाच्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीं पपुः सर्वे मधु तदा रसवत्फलमाददुः। उत्पत्य च ततः सर्वे वनपालान् समागतान् ताडयन्ति स्म शतशः सक्तान् मधुवने तदा। मधूनि द्रोणमात्राणि बाहुभिः परिगृह्यते पिबन्ति सहिताः सर्वे निघ्नन्ति स्म तथा परे। केचित् पीत्वा पविध्यन्ति मधूनि मधुपिङ्गलाः मधुच्चिष्टेन केचिच्च जघ्नुरन्योन्यमुत्कटाः। अपरे वृक्षमूले तु शाखां गृह्य व्यवस्थिताः अत्यर्थं च मदग्लानाः पर्णान्यास्तीर्यशेरते। उन्मत्तभूता प्लवगा मधुमत्ताश्च हृष्टवत् क्षिपन्ति च तदान्योन्यं स्खलन्ति च तथा परे। केचित् क्ष्वेलां प्रकुर्वन्ति केचित् कूजन्ति हृष्टवत् हरयो मधुना मत्ताः केचित् सुप्ता महीतले। कृत्वा किञ्चिद्धसन्त्यन्ये केचित् कुर्वन्ति चेतरत् कृत्वा किञ्चिद्वदन्त्यन्ये केचित् बुध्यन्ति चेतरत् येऽप्यत्र मधुपालाः सुप्रेष्यादधिमुखस्य तु तेऽपि तैर्वानरैर्भीमैः प्रतिषिद्धादिशो गताः। जानुभिस्तु प्रकृष्टाश्च एव मार्गं च दर्शिताः। अब्रुवन् करमोद्विग्ना गत्वा दधिमुखं वचः हनूमता दत्तवरैः हतं मधुवनं बलात्। वयं च जानुभिः कृष्टा देवमार्गं च दर्शिताः। ततो दधिमुखः क्रुद्धो वनपस्तत्र वानरः हतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरीन् इहागच्छत गच्छामो वानरान् बलदर्पितान् बलेन वारयिष्यामो मधुभक्षयतो वयं। श्रुत्वा दधिमुखस्येदं वचनं वानरर्षभाः पुनर्वीरा मधुवनं तेनैव सहिता ययुः। मध्ये चैषां दधिमुखः प्रगृह्य तरसा तरुं समभ्यधावद्वेगेन ते च सर्वे प्लवङ्गमाः। ते शिलापादपांश्चापि पर्वतांश्चापि वानराः गृहीत्वाभ्यगमन् क्रुद्धा यत्र ते कपिकुञ्जराः। ते स्वामि वचनं वीरा हृदयेष्ववसज्जत त्वरया ह्यभ्यधावन्त सालतालशिलायुधाः। वृक्षस्थांश्च तलस्थांश्च वानरान् बलदर्पितान् अभ्यक्रामंस्ततो वीराः
पालास्तत्र सहस्रशः अथ दृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवाः अभ्यधावन्तवेगेन हनुमत्प्रमुखास्तदा तं सवृक्षं महाबाहुम् आपतन्तं महाबलम् आर्यकं प्राहरत्तत्र बाहुभ्यां कुपितोऽङ्गदः मदान्धश्च न वेदैनम् आर्यकोऽयं ममेति सः अथैनं निष्पिपेशाशु वेगवद्वसुधातले स भग्नबाहूरुभुजो विह्वलशोणितोक्षितः मुमोह सहसा वीरो मुहूर्तं कपिकुञ्जरः स समाश्वस्य सहसा संक्रुद्धो राजमातुलः वानरान् वारयामास दण्डेन मधुमोहितान् स कथंचिद्विमुक्तस्तैः वानरैर्वानरर्षभः उवाचैकान्तमाश्रित्य भृत्यान् स्वान् समुपागतान् एते तिष्ठन्तु गच्छामो भर्तानो यत्र वानरः सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं चैवाङ्गदे दोषं श्रावयिष्यामि पार्थिवे अमर्षी वचनं श्रुत्वा घातयिष्यति वानरान् इष्टं मधुवनं ह्येतत् सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदं स वानरानिमान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवः स सुहृज्जनान् वध्याह्येते दुरात्मानो नृपाज्ञापरिभाविनः अमर्षप्रभवो रोषः सफलो नो भविष्यति एवमुक्त्वा दधिमुखो वनपालान् महाबलः जगाम सहसोत्पत्य वनपालैः समन्वितः निमेषान्तरमात्रेण स हि प्राप्तो वनालयः सहस्रांशुसुतो धीमान् सुग्रीवो यत्र वानरः रामं च लक्ष्मणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगतीम् आकाशान् निपपातः सन्निपत्य महावीर्यः सर्वैस्तैः परिवारितः हरिर्दधिमुखपालैः पालानां परमेश्वरः स दीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभो मूर्ध्ना चरणौ प्रत्यपीडयत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे दधिमुखखिलीकारो नाम द्विषष्टितमः सर्गः त्रिषष्टितमः सर्गः सुग्रीवहर्षः ततो मूर्ध्ना निपतितं वानरं वानरर्षभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः उत्तिष्ठोत्तिष्ठकस्मात्त्वं पादयोः पतितो मम अभयं ते भयं वीर सर्वमेवाभिधीयतां स तु विश्वासितस्तेन सुग्रीवेण महात्मना उत्थाय सुमहाप्राज्ञो वाक्यं दधिमुखो ब्रवीत् नैव ऋक्षरजसा राजन् न त्वया नापि वालिना वनं निसृष्टपूर्वं हि भक्षितं तच्च वानरैः येभिः प्रदर्शिताश्चैव वानरा वनरक्षिभिः मधून् यचिन्तयित्वेमान् भक्षयन्ति पिबन्ति च शिष्टमत्रापविध्यन्ति भक्षयन्ति तथा परे निवार्यमाणास्ते सर्वे भ्रुकुटिं दर्शयन्ति हि इमे हि संरब्धतराः तथा तैः सम्प्रदर्शिताः वारयन्तो वनात्तस्मात् क्रुद्धैर्वानरपुङ्गवैः ततस्तैर्बहुभिर्वीरैः वानरैर्वानरर्षभा संरक्तनयनैः क्रोधात् धरय प्रविचालिताः पाणिभिर्निहताः केचित् केचिज्जानुभिराहताः प्रकृष्टाश्च यथा कामं देवमार्गं च दर्शिताः
एवमेते हता शूराः त्वयि तिष्ठति भर्तरी कृत्स्नं मधुवनं चैव प्रकामं तैः प्रभक्ष्यते एवं विज्ञाप्यमानं तु सुग्रीवं वानरर्षभम् अपृच्छत्तं महाप्राज्ञो लक्ष्मणः परवीरः किमयं वानरो राजन् वनपप्रत्युपस्थितः कं चार्तमभिनिर्दिश्य दुःखितो वाक्यमब्रवीत् एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना लक्ष्मणं प्रत्युवाचेदं वाक्यं वाक्यविशारदः आर्यलक्ष्मणसम्प्राह वीरोदधिमुखकपिः अङ्गदप्रमुखैर्वीरैः भक्षितं मधुवानरैः विचित्य दक्षिणामाशाम् आगतैर्हरिपुङ्गवैः नैषामकृतकृत्यानाम् ईदृशस्यादुपक्रमः आगतैश्च प्रमथितं यथा मधुवनं हितैः धर्षितं च वनं कृत्स्नम् उपयुक्तं च वानरैः वनं यदभिपन्नं तैः साधितं कर्म वानरैः दृष्टा देवी न सन्देहो न चान्येन हनूमता न ह्यन्यः साधने हेतुः कर्मणोऽस्य हनूमतः कार्यसिद्धिर्मतिश्चैव तस्मिन् वानरपुङ्गवे व्यवसायश्च वीर्यं च श्रुतं चापि प्रतिष्ठितं जाम्बवान् यत्र नेता स्यात् अङ्गदश्च महाबलः हनुमांश्चाप्यधिष्ठाता न तस्य गतिरन्यता अङ्गदप्रमुखैर्वीरैः हतं मधुवनं किल वारयन्तश्च सहिताः तथा जानुभिराहताः एतदर्थमयं प्राप्तो वक्तुं मधुरवागिः नाम्ना दधिमुखो नाम हरिप्रख्यातविक्रमः दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः अभिगम्य तथा सर्वे पिबन्ति मधुवानराः न चाप्य दृष्ट्वा वैदेहीं विश्रुता पुरुषर्षभा वनं दत्तवरं दिव्यं धर्षयेयुर्वनौकसः ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः श्रुत्वा कर्णसुखां वाणीं सुग्रीववदनाच्युतां प्राहृष्यत भृशं रामो लक्ष्मणश्च महाबलः श्रुत्वा दधिमुखस्येदं सुग्रीवस्तु प्रहृष्य च वनपालं पुनर्वाक्यं सुग्रीवप्रत्यभाषत प्रीतोऽस्मि सोऽहं यद्भुक्तं वनं तैः कृतकर्मभिः मर्षितं मर्षणीयं च चेष्टितं कृतकर्मणाम् इच्छामि शीघ्रं हनुमत्प्रधानात् शाखामृगांस्तान् मृगराजदर्पान् द्रष्टुं कृतार्थान् सह राघवाभ्यां श्रोतुं च सीताधिगमे प्रयत्नम् प्रीतिस्फीताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गैः संहृष्टैः कर्मसिद्धिं विदित्वा बाह्वोरासन्नां सोतिमात्रं न नन्द इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सुग्रीवहर्षो नाम त्रिषष्टितमः सर्गः चतुष्षष्टितमः सर्गः हनूमद् आद्यागमनम् सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखकपिः राघवं लक्ष्मणं चैव सुग्रीवं चाभ्यवादयत् स प्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहितशूरैः दिवमेभोत्पपातः स यथैवागतः पूर्वं तथैव त्वरितं गतः निपत्य गगनाद् भूमौ तद्वनं प्रविवेशः स प्रविष्टो मधुवनं ददर्श हरियूथपान् विमदानुत्थितान् सर्वान् मेहमानान् मधुदकं सतानुपागमद्वीरो बद्ध्वा करपुटाञ्जलिम् उवाच वचनं श्लक्ष्णम् इदं हृष्टवदङ्गदं सौम्यरोषो न कर्तव्यो
यदेभिरभिवारितः अज्ञानाद्रक्षिभिक्रोधात् भवन्तः प्रतिषेधिताः युवराजस्त्वमीशश्च वनस्यास्य महाबल मूर्ख्यात् पूर्वं कृतो दोषः तं भवान् क्षन्तुमर्हति यथैह विपिता ते भूत् पूर्वं हरिगणेश्वरः तथा त्वमपि सुग्रीवो नान्यस्तु हरिसत्तम आख्यातं हि मया गत्वा पितृव्यस्य तवा नघ इहोपयानं सर्वेषां एतेषां वनचारिणां सत्वदागमनं श्रुत्वा सहैभिर्हरियूथफैः प्रहृष्टो न तु रुष्टोऽसौ वनं श्रुत्वा प्रदर्शितं प्रहृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रं प्रेषय सर्वांस्तान् इति होवाच पार्थिवः श्रुत्वा दधिमुखस्यैतत् वचनं श्लक्ष्णमङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यं वाक्यविशारदः शङ्के श्रुतोऽयं वृत्तान्तो रामेण हरियूथपाः तत्क्षमं नेहनस्थातुं कृते कार्ये परन्तपाः पीत्वा मधु यथा कामं विश्रान्ता वनचारिणः किं शेषं गमनं तत्र सुग्रीवो यत्र मे गुरुः सर्वे यथा मां वक्ष्यन्ति समेत्य हरियूथपाः तथास्मि कर्ता कर्तव्ये भवद्भिः परवानहं नाज्ञापयितुम् ईशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं दर्शयितुं मया ब्रुवतश्चाङ्गदस्यैवं श्रुत्वा वचनमव्ययम् प्रहृष्टमनसो वाक्यम् इदमूचुर्वनौकसः एवं वक्षति को राजन् प्रभुस्सन् वानरर्षभः ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते तव चेदं सुसदृशं वाक्यं नान्यस्य कस्यचित् सन्नतिर्हि तवाख्याति भविष्यत् शुभयोग्यताम् सर्वे वयमपि प्राप्ताः तत्र गन्तुं कृतक्षणाः स यत्र हरिवीराणां सुग्रीवपतिरव्ययः त्वया ह्यनुक्तैर्हरिभिः नैव शक्यं पदात्पदं क्वचिद् गन्तुं हरिश्रेष्ठ भ्रूमः सत्यमिदं तु ते एवं तु वदतां तेषाम् अङ्गदप्रत्यभाषत बाढं गच्छामयुत्युक्त्वा उत्पपातमहीतलाम् उत्पतन्तमनूत्पेतुः सर्वे ते हरियूथपाः कृत्वाकाशं निराकाशं यन्त्रोत्क्षिप्ता इवाचलाः तेऽम्बरं सहसोत्पत्य वेगवन्तप्लवङ्गमाः विनदन्तो महानादं घनावातेरिता यथा अङ्गदेह्यनुप्राप्ते सुग्रीवो वानराधिपः उवाच शोकोपहतं रामं कमललोचनं समाश्वसिः भद्रं ते दृष्टा देवी न संशयः नागन्तुमिह शक्यं तैः अतीते समये हि नः न मत्सकाशमागच्छेत् कृत्ये हि विनिपातिते युवराजो महाबाहुः प्लवतां प्रवरोऽङ्गदः यद्यप्यकृतकृत्यानां ईदृशस्यादुपक्रमः भवेत् स दीनवदनो भ्रान्तविप्लुतमानसः पितृपैतामहं चैतत् पूर्वकैरभिरक्षितं न मे मधुवनं हन्यात् अहृष्टप्लवगेश्वरः कौसल्या सुप्रजा राम समाश्वसिः सुव्रता दृष्टा देवि न सन्देहो न चान्येन हनूमता न ह्यन्यः कर्मणो हेतुः साधनेऽस्य हनूमतः हनूमतिः सिद्धिश्च मतिश्च मतिसत्तमा व्यवसायश्च वीर्यं च सूर्ये तेज इव ध्रुवं जाम्बवान् यत्र नेता स्यात् अङ्गदश्च बलेश्वरः हनुमांश्चाप्यधिष्ठाता न तस्य गतिरन्यथा मा भूश्चिन्ता समायुक्तः सम्प्रत्यमितविक्रमा
ततः किल किला शब्दं शुश्रावासन्नमम्बरे हनुमत्कर्म दृप्तानां नर्दतां काननौकसां किष्किन्धाम् उपयातानां सिद्धिं कथयतामिव ततः श्रुत्वा निनादं तं कपीनां कपिसत्तमः आयतास्थितलाङ्गूलः सोऽभवद्धृष्टमानसः आजग्मुस्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनूमन्तं च वानरं तेऽङ्गदप्रमुखा वीराः प्रहृष्टाश्च मुदान्विताः निपेतुर्हरिराजस्य समीपे राघवस्य च हनुमांश्च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवायन्यवेदयत् निश्चितार्थस्ततस्तस्मिन् सुग्रीवपवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतं बहुमानदवैक्षत प्रीत्याचरममाणोऽथ राघवः परवीरः बहुमानेन महता हनूमन्तम् अवैक्षत इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनूमदाद्यागमनं नाम चतुष्षष्टितमः सर्गः पञ्चषष्टितमः सर्गः चूडामणिप्रदानम् ततः प्रस्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं युवराजं पुरस्कृत्य सुग्रीवमभिवाद्य च प्रवृत्तिमथ सीतायाः प्रवक्तुमुपचक्रमुः रावणान्तःपुरे रोधं राक्षसीभिश्च तर्जनं रामे समनुरागं च यश्चायं समयकृतः एतदाख्यानिते सर्वे हरयो रामसन्निधौ वैदेहीमक्षतां श्रुत्वा रामस्तूत्तरमब्रवीत् क्व सीता वर्तते देवी कथं च मयि वर्तते एतन्मे सर्वमाख्यात वैदेहीं प्रतिवानराः रामस्य गतितं श्रुत्वा हरयो रामसन्निधौ चोदयन्ति हनूमन्तं सीतावृन्तान्तको दिवत् श्रुत्वा ते वचनं तेषां हनुमान्मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै तां दिशं प्रति उवाच वाक्यं वाक्यज्ञः सीताया दर्शनं यथा समुद्रं लङ्घयित्वाहं शतयोजनमायतम् अगच्छं जानकीं सीतां मार्गमाणो दिदृक्षया तत्र लङ्केति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे तत्र सीता मया दृष्टा रावणान्तःपुरे सती सन्यस्य त्वयि जीवन्ती रामा राममनोरथं दृष्टा मे राक्षसी मध्ये तर्जमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिः रक्षिता प्रमदावने दुःखमापद्यते देवी तवा दुःखोचिता सती रावणान्तःपुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणीधराधीना त्वयि चिन्तापरायणा अधश्चय्या विवर्णाङ्गी पद्मिनी वहिमागमे रावणाद् विनिवृत्तार्था मर्तव्यकृतनिश्चया देवी कथं चित्काकुत्स्थ त्वन्मना मार्गिता मया इक्ष्वाकुवंशविख्यातिं शनैः कीर्तयता नघा सा मया नरशार्दूल विश्वासमुपपादिता ततः सम्भाषिता देवी सर्वमर्थं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिश्चास्यास्तथा त्वयि एवं मया महाभागा दृष्टा जनकनन्दिनी उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषर्षभा अभिज्ञानं च मे दत्तं यथावृत्तं तवान्तिके चित्रकूटे महाप्राज्ञ वायसं प्रति राघवा
विज्ञाप्यश्च नरव्याघ्रो रामो वायुसुतत्वया अखिलेनेह यद्दृष्टम् इति मामाह जानकी अयम् चास्मे प्रदातव्यो यत्नात् सुपरिरक्षितः ब्रुवता वचनान्येवं सुग्रीवस्योपशृण्वतः एष चूडामणि श्रीमान् मया सुपरिरक्षितः मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रनष्टे तिलके तं किल स्मर्तुमर्हसि एष निर्यातित श्रीमान् मया ते वारिसम्भवः एवं दृष्ट्वा प्रमोदिष्ये व्यसने स्वामिवानघा जीवितं धारयिष्यामि मासं दशरथात्मजा ऊर्ध्वं मासान्न जीवेयं रक्षसां वशमागता इति मामब्रवीत् सीता कृशाङ्गी वरवर्णिनी रावणान्तःपुरे रुद्धा मृगीवोत्फुल्ललोचना एतदेव मयाख्यातं सर्वं राघव यद्यथा सर्वथा सागरजले सन्तारप्रविधीयतां तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्चाभिज्ञानं राघवाय प्रदाय देव्या चाख्यातं सर्वमेवानुपूर्व्यात् वाचा सम्पूर्णं वायुपुत्रशशंस इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे चूडामणिप्रदानं नाम पञ्चषष्टितमः सर्गः षट्षष्टितमः सर्गः सीताभाषितप्रश्नः एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा प्ररुरोदसलक्ष्मणः तं तु दृष्ट्वा मणिश्रेष्ठं राघवशोककर्षितः नेत्राभ्याम् अश्रुपूर्णाभ्याम् सुग्रीवमिदमब्रवीत् यथैव धेनुस्रवती स्नेहाद्वत्सस्य वत्सला तथा ममापि हृदयं मणिरत्नस्य दर्शनात् मणिरत्नमिदं दत्तं वैदेह्याश्वशुरेण मे वधूकाले यथा बद्धम् अधिकं मूर्ध्नि शोभते अयं हि जलसम्भूतो मणिस्सज्जनपूजितः यज्ञे परमतुष्टेन दत्तशक्रेण धीमता इमं दृष्ट्वा मणिश्रेष्ठं यथा तातस्य दर्शनम् अद्यास्म्यवगतः सौम्य वैदेहस्य तथा विभोः अयं हि शोभते तस्याः प्रियाया मूर्ध्नि मे मणिः अद्यास्य दर्शनेनाहं प्राप्तां तामिव चिन्तये किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः पिपासुमिवतो येन सिञ्चन्ति वाक्यवारिणा इतस्तु किं दुःखतरं यदि मम वारिसम्भवं मणिं पश्यामि सौमित्रे वैदेही मागतं विना चिरं जीवति वैदेही यदि मासं धरिष्यति न जीवेयं क्षणमपि विना ताम् असिते क्षणां नयमामपि तं देशं यत्र दृष्टा मम प्रिया न तिष्ठेयं क्षणमपि प्रवृत्तिमुपलभ्य च कथं सा मम शुश्रोणी भीरुभीरुस्सती सदा भयावहानां घोराणां मध्ये तिष्ठति रक्षसां शारदस्तिमिरोन्मुक्तो नूनं चन्द्रयिवाम्बुदैः आवृतं वदनं तस्य न विराजति राक्षसैः किमाह सीता हनुमं तत्त्वतः कथयाद्य मे एतेन खलु जीविष्ये भेषजेनातुरो यथा मधुरा मधुरालापा किमाह मम भामिनी मद्विहीनावरारोहा हनुमन् कथयस्व मे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सीताभाषितप्रश्नो नाम षट्षष्टितमः सर्गः।
सप्तषष्टितमः सर्गः सीताभाषितानुवचनम् एवमुक्तस्तु हनुमान् राघवेण महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे इदमुक्तवती देवी जानकी पुरुषर्षभा पूर्ववृत्तमभिज्ञानं चित्रकूटे यथा तथं सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोत्पत्य विददारस्तनान्तरे पर्यायेण च सुप्तस्त्वं देव्यङ्के परताग्रजा पुनश्च किल पक्षी स देव्या जनयति व्यथां पुनः पुनरुपागम्य विरराधभृशं किल ततस्त्वं बोधितस्तस्याः शोणितेन समुक्षितः वायसेन च तेनैवं सततं बाध्यमानया बोधितः किल देव्या त्वं सुखसुप्तपरन्तप तां तु दृष्ट्वा महाबाहो दारितां च स्तनान्तरे आशीविष इव क्रुद्धो निःश्वसन्नभ्यभाषथाः नखाग्रैः केन ते भीरु दारितं तु स्तनान्तरं कक्रीडति सरोषेण पञ्चवक्त्रेण भोगिनां निरीक्षमाणः सहसा पायसं समवैक्षथाः नखैः सरुधिरैस्तीक्ष्णैः तामेवाभिमुखं स्थितं सुतः किल सशक्रस्य वायसः पततां वरः धरान्तरचरः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन्महाबाहो कोपसंवर्तिते क्षणः वायसे त्वं कृथा क्रूरां मतिं मतिमतां वर सदर्भं संस्तराद् गृह्य ब्रह्मास्त्रेण ह्यजो जयः सदीप्त इव कालाग्निः जज्वालाभिमुखः खगं क्षिप्तवां स्वं प्रदीप्तं हि दर्भं तं वायसं प्रति ततस्तु वायसं दीप्तः सदर्भोऽनुजगामः स पित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य त्रातारं नाधिगच्छति पुनरेवागतस्त्रस्तः त्वत्सकाशमरिन्दमा सतम निपतितं भूमौ शरण्यः शरणागतं वदार्हमपि काकुत्स्थ कृपया पर्यपालयः मोघमस्त्रं न शक्यं तु कर्तुमित्येव राघव भवांस्तस्याक्षिकाकस्य हीनस्ति स्म स दक्षिणं रामत्वां स नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तु तदा काकः प्रतिपेदे स्वमालयम् एवमस्त्रविदां श्रेष्ठः सत्त्ववां शीलवानपि किमर्थमस्त्रं रक्षस्सु न योजयति राघवः न नागा नापि गन्धर्वा नासुरा न मरुद्गणाः न च सर्वे रणे शक्ता रामं प्रति समासितुं तस्य वीर्यवतः कश्चित् यद्यस्ति मयि सम्भ्रमः क्षिप्रं सुनिशितैर्बाणैः हन्यतां युधि रावणः भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्थं नरवरो न मां रक्षति राघवः शक्तौ तौ पुरुषव्याघ्रौ वायुवग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चित् महदस्ति न संशयः समर्थावपि तौ यन्मां नावेक्षेते परन्तपौ वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितं पुनरप्यहमार्यां ताम् इदं वचनमब्रवम् त्वच्छोकविमुखो रामो देवि सत्येन ते शपे रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते कथञ्चित् भवती दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानाम् अन्तं द्रक्षसि भामिनी तावुभौ नरशार्दूलौ राजपुत्रावनिन्दितौ त्वद्दर्शनकृतोत्साहौ
लंकां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बांधवं राघवस्त्वां वरारोहे स्वां पुरीं नयिता ध्रुवं यत्तु रामो विजानीयात् अभिज्ञानमनिन्दिते प्रीतिसञ्जननं तस्य प्रदातुं त्वमिहार्हसि साभिवीक्ष्य दिशः सर्वा वेन्युद्ग्रथनमुत्तमं मुक्त्वा वस्त्राद्ददो मह्यं मणिमेतं महाबला प्रतिगृह्य मणिं दिव्यं तव हेतो रघुद्वः शिरसा तां प्रणम्यार्याम् अहमागमने त्वरे गमने च कृतोत्साहम् अवेक्ष्य वरवर्णिनी विवर्धमानं च हि माम् उवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पसंदिग्धभाषिणी ममोत्पतनसंभ्रान्ता शोकवेगसमाहता हनुमन्सिंहसंकाशौ तावुभौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयं मामुवाच ततः सीता सभाग्योऽसि महाकपे यद्रक्षसि महाबाहुं रामं कमललोचनं लक्ष्मणञ्च महाबाहुं देवरं मे यशस्विनं सीतयाप्येव मुक्तोऽहम् अब्रवं मैथिलीं तथा पृष्टमारोह मे देवी क्षिप्रं जनकनन्दिनी यावत्ते दर्शयाम यद्य सुग्रीवं स लक्ष्मणं राघवं च महाभागे भर्तारमसिते क्षणे साब्रवीन्मां ततो देवी नैष धर्मो महाकपे यत्ते पृष्टं शिशे वेहं स्ववशा हरिपुङ्गवा पुरा च यदहं वीर स्पृष्टागात्रेषु रक्षसा तत्राहं किं करिष्यामि कालेनोपनिपीडिता गच्छत्वं कपिशार्दूल यत्रत्रौ नृपते सुतौ इत्येवं सा समाभाष्य भूयः सन्देष्टुमास्थिता यथा च स महाबाहुः मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च तेऽध्वास्तु हरिप्रवीर एतत्तवार्या नृपराजसिंह सीता वच प्राह विषादपूर्वं एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धत्स्व सीतां कुशलां समग्राम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुंदरकांडे सीता भाषितानुवचनं नाम सप्तषष्टितमः सर्गः अष्टषष्टितमः सर्गः हनुमत्समाश्वासवचनानुवादः अताहमुत्तरं देव्या पुनरुक्तः स सम्भ्रमः तव स्नेहान्नरव्याघ्र सौहार्दात् अनुमान्य वै एवं बहुविधं वाच्यो रामो दाशरथिस्त्वया यथा मामाप्नुयाच्छीघ्रं हत्वा रावणमाहवे यदि वा मन्यसे वीर वसैकाहमरिन्दमा कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चाप्यल्पभाग्यायाः सान्निध्यात्तव वानरा अस्य शोकविपाकस्य मुहूर्तं स्याद्विमोक्षणं गते हि त्वयि विक्रान्ते पुनरागमनाय वै प्राणानामपि सन्देहो मम स्यान्नात्र संशयः तव दर्शनजः शोको भूयो मां परितापयेत् दुःखात् दुःखपराभूतां दुर्गतां दुःखभागिनीम् अयं च वीरसन्देहः तिष्ठतीव ममाग्रतः सुमहांस्त्वत्सहायेषु हरिवृक्षेषु हरीश्वरा कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हरिवृक्षसैन्यानि तौ वा नरवरात्मजौ
त्रयाणामेव भूतानां सागरस्यास्य लंघने शक्तिस्याद्वैनते यस्य वायोर्वा तव वा नघा तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं त्वं हि कार्यविदां वरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तपरवीरघ्न यशस्यस्ते बलोदयः बलैः समग्रैर्यदि मां हत्वा रावणमाहवे विजयी स्वां पुरीं रामो नयेत्तत्स्याद्दशस्करं यथाहं तस्य वीरस्य वनात् उपधिनाहृता रक्षसात् सद्भयादेव तथा नार्हति राघवः बलैस्तु संकुलां कृत्वा लंकां परबलार्दनः मां नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत् तद्यता तस्य विक्रांतं अनुरूपं महात्मनः भवत्याह वशूरस्य तथा त्वं उपपादया तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्याहं ततशेषं वाक्यमुत्तरमब्रवं देवि हरिरुक्षसैन्यानां ईश्वरप्लवतां वरः सुग्रीवसत्त्वसंपन्नः तवार्थे कृतनिश्चयः तस्य विक्रमसंपन्नाः सत्त्ववन्तो महाबलाः मनःसंकल्पसंपाता निदेशे हरयस्थिताः येषां नोपरिनाधस्तात् न तिर्यक् सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमित तेजसः असकृतैर्महाभागैः वानरैर्बलदर्पितैः प्रदक्षिणीकृता भूमिः वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तप्रत्यवरः कश्चित् नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टा प्रेष्यन्ते प्रेष्यन्ते हीतरे जनाः तदलं परितापेन देवि मन्युर्व्यपैतुते एकोत्पातेन ते लंकां येष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्याविबोधितौ त्वत्सकाशं महाभागे नृसिंहावागमिष्यतः अरिघ्नं सिंहसंकाशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं नखधंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि संगतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानां अचिराच्छ्रोष्यसि स्वनं निवृत्तवनवासं च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवं ततो मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता जगाम शान्तिं मम मैथिलात्मजा तवापि शोकेन तदाभिपीडिता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमत्समाश्वासवचनानुवादो नाम अष्टषष्टितमः सर्गः श्रीमद्वाल्मीकिरामायणे सुन्दरकाण्डः सम्पूर्णः आदित्यहृदयं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यमक्षय्यं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं
पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवान् सुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनदकालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या श्यश्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टामार्ताण्ड अंशुमान् हिरण्यगर्भशिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रं विन्ध्यवीथीप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वै भूतं तदेव सृजति प्रभुः पायत्येष तपत्येष परिषत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष चैवाग्निहोत्रञ्च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधेतस्य धृतोऽभवत् अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे आदित्यहृदयं नाम सप्तोत्तरशततमः सर्गः श्रीरामपट्टाभिषेकः शिरस्यञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं पूजिता मामिका माता दत्तं राज्यमिदं मम तद्ददामि पुनस्तुभ्यं यथा त्वं अददा मम धुरमुकाकिनान्यस्तां वृषभेण बलीयसा
किशोरीव गुरुं भारं नवोडुमहमुत्सहे वारिवेगे न महता भिन्नस्सेतुरिवक्षरन् दुर्बन्धनमिदं मन्ये राज्यच्छिद्रमसंवृतं गतिं खर इवाश्वस्य हंसस्येव च वायसः नान्वेतु मुत्सहे राम तव मार्गमरिन्दम यथाचारोपितो वृक्षो जातश्चान्तरनिवेशने महांश सुदुरारोहो महास्कन्दप्रशाखवान् शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थं यस्य हेतोस्सरोप्यते येषोपमा महाबाहो त्वदर्थं वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वं भक्तान् भृत्यान्न शाधिः जगदद्याभिषिक्तं त्वाम् अनुपश्यतु सर्वतः प्रतपन्तम् इवादित्यं मध्याह्ने दीप्ततेजसं तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव यावदा वर्तते चक्रं यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय भरतस्य वच श्रुत्वा रामपरपुरञ्जयः तथेति प्रतिजग्राह निशसादासने शुभे ततःशत्रुघ्नवचनान् निपुणाश्मश्रुवर्धकाः सुखहस्ताशुशीघ्राश्च राघवं पर्युपासत पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे विशोधितजटस्नातः चित्रमाल्यानुलेपनः महार्हवसनो रामः तस्थौ तत्र श्रियाज्वलन् प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः प्रतिकर्म च सीतायाः सर्वादशरथस्त्रियः आत्मनैव तदा चक्रुः मनस्विन्यो मनोहरं ततो वानरपत्नीनां सर्वासामेव शोभनं चकारयत्नात् कौसल्या प्रहृष्टा पुत्रलालसा ततःशत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयत्वाभिचक्राम रथं सर्वाङ्गशोभनम् अर्कमण्डलसङ्काशं दिव्यं दृष्ट्वा रथोत्तमम् आरुरोह महाबाहु रामः सत्यपराक्रमः सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युती स्नातु दिव्यनिभैर्वस्त्रैः जग्मतु शुभकुण्डलौ पराभरणसम्पन्ना ययुस्ताशुभकुण्डलाः सुग्रीवपत्न्यः सीता च द्रष्टुं नगरमुत्सुकाः अयोध्यायां तु सचिवा राज्ञो दशरथस्य ये पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवत् अशोको विजयश्चैव सुमन्त्रश्चैव संगताः मन्त्रयन् रामवृद्ध्यर्थं वृद्ध्यर्थं नगरस्य च सर्वमेवाभिषेकार्थं जयार्हस्य महात्मनः कर्तुमर्हसि रामस्य यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितं नगरान्निर्ययुर्तूर्णं रामदर्शनबुद्धयः हरियुक्तं सहस्राक्षो रथमिन्द्र इवानघः प्रययौ रथमास्थाय रामो नगरमुत्तमं जग्राह भरतो रश्मीन् शत्रुघ्नश्चत्रमाददे लक्ष्मणो व्यजनं तस्य मूर्ध्नि सम्पर्यवीजयत् श्वेतं च बालव्यजनं जग्राह पुरतस्थितः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः ऋषिसङ्घैस्तदाकाशे देवैश्च समरुद्गणैः तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः ततः शत्रुञ्जयं नाम
कुञ्जरं पर्वतोपमं आरुरोह महातेजाः सुग्रीवप्लवगर्षभः नवनागसहस्राणि ययुरास्थाय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीनां च निस्वनैः प्रययो पुरुषव्याघ्रः तां पुरीं हर्म्यमालिनीं ददृशुस्ते समायान्तं राघवं सपुरःसरं विराजमानं वपुषा रथेनातिरथं तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानं भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्वृतः श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः स पुरोगामिभिस्तूर्यैः तालस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैः मङ्गलानि ययो वृतः अक्षतं जातरूपं च गावकन्यास्तथा द्विजाः न रामोदकहस्ताश्च रामस्य पुरतो ययुः सख्यं च रामः सुग्रीवे प्रभावं चानिलात्मजे वानराणां च तत्कर्म राक्षसानां च तद्बलं विभीषणस्य संयोगम् आचचक्षे च मन्त्रिणां श्रुत्वा तु विस्मयं जग्मुः अयोध्यापुरवासिनः द्युतिमाने तदाख्याय रामो वानरसंवृतः हृष्टपुष्टजनाकीर्णाम् अयोध्यां प्रविवेशः ततो ह्यभ्युच्छ्रयन् पौराः पताकास्ते गृहे गृहे ऐक्ष्वाकाद्युषितं रम्यम् आससादपितुर्गृहम् अथाब्रवीद् राजपुत्रो भरतं धर्मिणां वरम् अर्थोपहितया वाचा मधुरं रघुनन्दनः पितुर्भवनम् आसाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीमभिवादया यच्च मद्भवनं श्रेष्ठं शाशोकवनिकं महत् मुक्ता वैदूर्यसङ्कीर्णं सुग्रीवाय निवेदया तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयं ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशु क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरो घटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्यूषसमये चतुर्णां सागरांभसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुत वानराः एवमुक्ता महात्मानो वानराः वारणोपमाः उत्पेतुर्गगनं शीघ्रं गरुडानिलशीघ्रगाः जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः ऋषभश्चैव कलशाने जलपूर्णानथानयन् नदीशतानां पञ्चानां जलं कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशं जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितं ऋषभो दक्षिणात् पूर्णं समुद्राज्जलमाहरत् रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटं गवयः पश्चिमात्तोयम् आजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः उत्तराच्च जलं शीघ्रं गरुडानिलविक्रमः आजहारसधर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैः आनीतं प्रेक्ष्यतज्जलम् अभिषेकाय रामस्य शत्रुघ्नसचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च न्यवेदयत् ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं न्यवेशयत्
वसिष्ठो वामदेवश्च जाबालिरथकाश्यपः कात्यायनस्सु यज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा योधैश्चैवाभ्यषिञ्चस्ते सम्प्रहृष्टाः सनेगमैः सर्वौषधिरसैर्दिव्यैः दैवतैरनभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तपुरा येन मनुस्तं दीप्ततेजसं तस्यान्बवाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाजनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेन ततः पश्चात् वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोक्षतराघवः क्षत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डरं शुभं श्वेतं च बालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुः वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुर्देवगन्धर्वा नदतुश्चाप्सरोगणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिस्सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवु राघवोत्सवे सहस्रशतमश्वानां धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः त्रिंशत्कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मिप्रतीकाशं काञ्चनीं मणिविग्रहां सुग्रीवाय स्रजं दिव्यां प्रायच्छन्मनुजर्षभः वैदूर्यमणिचित्रे च चन्द्ररश्मिविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामः चन्द्ररश्मिसमप्रभम् अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्षमाणा वै देही प्रददौ वायुसूनवे अवमुच्यात्मनकण्टाद्धारं जनकनन्दिनी अवैक्षतहरीन् सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्ठासि भामिनी तेजो धृतिर्यशो दाक्ष्यं सामर्थ्यं विनयो नयः पौरुषं विक्रमो बुद्धिः यस्मिन्नेतानि नित्यदा ददौ सा वायुपुत्राय तं हारमसिते क्षणा हनुमांस्तेन हारेण शुशुभे वानरर्षभः चन्द्रांशुचयगौरेण श्वेताभ्रेण यथाचलः ततो विविधमयिन्दाभ्यां नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्वे वानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैवं यथार्हं प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमाञ्जाम्बवांस्तथा सर्वे वानरमुख्याश्च रामेणाक्लिष्टकर्मणा यथार्हं पूजिताः सर्वे कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथा गतं नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विसृष्टा पार्थिवेन्द्रेण किष्किन्दाम् अभ्युपागमन्
सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीं विभीषणोऽपि धर्मात्मा सहतैर्नैऋतर्षभैः लब्ध्वा कुलधनं राजा लंकां प्रायात् विभीषणः स राज्यमखिलं शासन् निहतारिर्महायशाः राघवः परमोदारो रराजपरया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आतिष्ठ धर्मज्ञ मया सहे मां गां पूर्वराजाद्युषितां बलेन तुल्यं मया त्वं पितृभिर्धृताया तां यौवराज्ये धुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरुपैति योगं नियुज्यमानोऽपि च यौवराज्ये ततोऽभ्यषिञ्चत् भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन चासकृत् अन्यैश्च विविधैर्यज्ञैः अयजत् पार्थिवात्मजः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेधानाजक्रे सदश्वान् भूरिदक्षिणान् आजानुलम्बबाहुः स महास्कन्दप्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुहृज्ञातिबान्धवैः न पर्यदेवन् विधवा न च व्यालकृतं भयं न व्याधिजं भयं वापि रामे राज्यं प्रशासति निर्दस्युरभवल्लोको नानर्थकञ्चिदस्पृशत् न च स्म वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमेवासीत् सर्वो धर्मपरो भवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति नित्यपुष्पा नित्यफलाः तरवस्कन्धविस्तृताः कालेव ऋषी च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणा क्षत्रिया वैश्याः शूद्रालोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टास्वैरेव कर्मभिः आसन् प्रजा धर्मरता रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठेत् शृणुयाल्लोके नरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजयते राजा रिपुंश्चाप्यधितिष्ठति राघवेण यथा माता सुमित्रा लक्ष्मणेन च भरतेन च कैकेयी जीवपुत्रास्तथा स्त्रियः भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति यैदं काव्यम् आर्षं वाल्मीकिना कृतं श्रद्धधानोजितक्रोधो दुर्गाण्यतितरत्यसौ समागमं प्रवासान्ते लभते चापि बान्धवैः प्रार्थितां च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वताम्
विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेत महीं राजा प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रजस्वला श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंश्च पटं क्षेमम् इतिहासं पुरातनं सर्वपापै प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियैरद्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नं शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुः हरिर्नारायणप्रभुः साक्षाद्रामो रघुश्रेष्ठो शेषो लक्ष्मण उच्यते कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्याः सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुवि चार्थसिद्धिम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं शुभं च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करं हृद्धि कामैः एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरत विश्रब्धं बलं विष्णो प्रवर्धतां देवाश्च सर्वे तुष्यन्ति ग्रहणाच्छ्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये क्षेमां संहिता मृषिणा कृतां लेखयन्तीह च नराः तेषां वासस्त्रिविष्टपे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे श्रीरामपट्टाभिषेको नाम एकत्रिंशदुत्तरशततमः सर्गः श्रीराम जयम्।